श्री स्वामी पुष्करिणिका श्री स्वामी पुष्करिणिका श्री स्वामी पुष्करिणिका आप्लवनिर्मलाङ्गाः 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 श्रेयोर्थिनो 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 हरविरिञ्चि सनन्दनाद्याः हरविरिञ्चि सनन्दनाद्याः हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति द्वारे वसन्ति द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः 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 श्रीवेङ्कटाचलपते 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 तव सुप्रभातं तव सुप्रभातं तव सुप्रभातं श्री स्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्री स्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्री स्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्चि सनन्दनाद्याः श्रेयोर्थिनो हरविरिञ्चि सनन्दनाद्याः श्रेयोर्थिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातं श्रीवेङ्कटाचलपते तव सुप्रभातं श्रीवेङ्कटाचलपते तव सुप्रभातं श्री स्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्चि सनन्दनाद्याः श्री स्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्चि सनन्दनाद्याः श्री स्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातं द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातं द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातं श्री स्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्।